स्वयं शृणामो लक्ष्मणमुनि प्रतिगृह्णातु मामकं प्रसादयति यत्सूक्तिस्वाधीनपतिनां श्रुतिं यो नित्यमच्युतपदाम्बुज युग्मरुग्मव्यामोहतस्तैतराणि तराजमेने स एकसन्धो रामानुजस्य चरणं प्रपद्ये वरदं जगदाद्रीशं श्रीनिधिं करुणानिधिं शरण्यं शरणं यामि प्रणतार्तिहरं हरिं बहिरन्तस्तमच्छेदि ज्योतिर्वन्दे सुदर्शनं येनाव्याहतसङ्कल्पं वस्तुलक्ष्मीधरं विदुः यतीन्द्रगणभाष्यार्थः व्यासं सुदर्शनार्यन्तं वन्दे कूलकुलाद्भुतं श्रीमान् वेङ्कटनाथार्यः श्री वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा. இப்போ இந்த சபையினுடைய உத்தேசம் என்னன்னா, ஆரம்பத்துல உத்தேசம் யாருக்கு விவக்ஷ இருக்கோ அவ விஷயம் சொல்லலாம். இது முதல் உத்தேசம். ரெண்டாவது லெவல்ல உத்தேசம் என்னன்னு கேட்டா, யாருக்கு கேள்விகள் இருக்கோ அவர்கள் கேள்விகளை கேட்கலாம், பிரச்சனைகள் பண்ணலாம். இது ரெண்டாவது உத்தேசம். மூணாவது உத்தேசம் என்னன்னு கேட்டா, விசேஷ விசாரங்கள் பண்ணலாம். விசேஷ விசாரங்கள், ஒரு விஷயத்தை எடுத்துட்டு விசாரங்கள் அப்படியும் பண்ணலாம். இந்த மூணு விதமாயும் இந்த இது ஒவ்வொரு ஸ்டெப் பை ஸ்டெப்பா போகணும். இப்போ சில பேரால ஒரு விஷயத்த சொல்ல முடியும்னா ஒரு விஷயத்த சாதிக்கலாம். சில பேரால கேள்விகள் கேட்க முடியும்னா கேள்விகள் கேட்கலாம். சில பேர் விசேஷ விசாரம் பண்ண முடியும் அப்படின்னா விசேஷ விசாரங்கள் பண்ணலாம். எதுவுமே நிர்பந்தம் இல்லை. ஒரு காலக்கிரமத்துல நம்ம என்ன பண்ணோம், ஒவ்வொரு தடவை யாராவது வேற ஒரு வித்வான் ஒருத்தரை கூட்டு அவளையும் கலந்துக்க சொல்லுவோம். அதனால நமக்கும் என்னன்னா ஒரு ஏதோ இங்கிலீஷ்ல இன்புட்ஸ்ன்னு சொல்றாள் இல்லையோ, அவகிட்ட இருந்து சில விஷயங்கள் நமக்கு கிடைக்கலாம். இதான் ஸ்திதி. இது இப்போ முதல்ல நம்ம சுதர்சனாச்சாரியர் கேள்வி கேட்டார். சப்தாந்தரே கர்மபேதா அப்படின்னு சூத்திரம் இருக்கு. இதுல சம்ஸ்கிருதத்திலே சொல்றேன், நம்ம எல்லாம் சம்ஸ்கிருதம் கேட்டு. சப்தாந்தரே கர்மபேதா இது पूर्वमीमांसायां सूत्रमस्ति. शब्दांतर अभ्यास संख्या संज्ञा गुण प्रकरणांतराणि इति कर्मभेद प्रमाणानि उक्तानि. कर्मभेदे एतानि प्रमाणानि द्वितीयाध्याये उक्तानि. तत्र द्वितीयाध्याये द्वितीयपादम् आरभ्य अयं विचारः वर्तते. नाना शब्दादिभेदात् इत्यधिकरणे श्रीभाष्यकारैः अयमेव विषयः प्रस्तुतः. शब्दादिभेदात् उपासनानि ब्रह्मोपासनानि नाना इति तत्र अर्थः. अयं विषयः पूर्वमीमांसायामेव शब्दान्तरादिभिः कर्मभेदः शब्दान्तरादिभिः कर्मभेदः इति पूर्वमीमांसायां सिद्धः किल, तर्हि किमर्थं पुनः उत्थापनम् इति प्रश्नं विधाय वेदान्तवाक्यानि अविधेयज्ञानपराणि इति कुदृष्टिनिरासार्थम् इत्युक्तम्. वेदान्तवाक्यानि अविधेयं ज्ञानं प्रतिपादयन्ति, उपासनविधायकानि न भवन्ति इति कुदृष्टि निरासार्थम. यदि उपासना विधायकानि भवन्ति, उपासना विधायकानि यदि भवन्ति तर्हि नाना शब्दादि भेदादिति प्रवर्तते. उपासनामपि कर्मैव विधेयमेव किल. उपासनं विधेयम् अविधेयं न इति. तत्र एतैः सुदर्शनाचार्यैः पृष्टमस्ति.
तर्हि एकं वा संयोगरूपचोदनाख्या विशेषादिति ऐक्यप्रतिपादकं सूत्रं किमर्थम्? कर्मभेदप्रतिपादकसूत्रम् अस्ति चेत् यत्र तु कर्मभेदकानि एतानि प्रमाणानि न सन्ति तत्र कर्मैक्यं स्वतः सिद्धमेव। एकं वा संयोगरूपचोदनाख्या विशेषादि सूत्रं किमर्थम् इति तत्र तत् सूत्रम् अनावश्यकमेव किल इति चेत् मया एवं चिन्तितम्। इदं सूत्रम् ऐक्ये प्रमाणं भवति, शब्दान्तरादयः भेदे प्रमाणानि भवन्ति इति कश्चन भेदः वर्तते। न भेदे प्रमाणानि निमित्तानि न सन्ति चेत् स्वरसतः ऐक्यमेव भवति किल इति तेषां प्रश्नः। किमर्थं सूत्रं भेदकप्रमाणं नास्ति चेत् किम् ऐक्यमेव भविष्यति? सत्यं तत्र एवं तत्र समाधानं भवति। इदं सूत्रम् अपवादसूत्रम्। शब्दान्तरादिभिः कर्मभेदः सिद्धः। कुत्रचित् शब्दान्तरादि आभासः भवति। शब्दान्तरादि आभासः भवति। शब्दान्तरमस्ति, अभ्यासः अस्ति, संज्ञा वर्तते, संज्ञाभेदः वर्तते। संज्ञाभेदे किल कर्मभेदः, संज्ञाभेदः वर्तते इति आभासः। वस्तुतः संज्ञाभेदो नास्ति, वस्तुतः रूपभेदो नास्ति, वस्तुतः गुणभेदः। गुणात् कर्मभेदः तत्र उक्तः। षट्सु गुणात् कर्मभेदः एकः। अत्र रूपशब्देन व्यवहारः। रूपमपि गुणः एव। रूपमिति शब्देन गुणः उच्यते। तत्र गुणभेदः अस्ति इति शङ्कायां तत्र गुणभेदः नास्ति। संयोगः, फलसंयोगः अविशिष्टः, रूपम् अविशिष्टम् इति कथनार्थम् इदं सूत्रम्। इति कथनार्थम् इदं सूत्रम् इति समाधानम् अत्र। अत्र अद्य कः किं वक्ष्यति इति भवन्तः वदन्तु। कोऽपि इदानीं वाक्यार्थ गोपालकृष्ण महोदयः इदानीं मङ्गलश्लोकविषये किञ्चित् वक्तुं वदतु। मङ्गलश्लोकादेव आरभ्यते चेत् एवं समीचीनं वदन्तु। समीचीनं भवति इति मम। अहमपि अनन्तरं वदामि कमपि विषयं। वदतु भो। अखिल भुवन जन्मस्थेम भंगादिलीले विनत विविध भूत व्रात रक्षैक दीक्षे श्रुति शिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतोपरस्मिन् शेमुषी भक्ति रूपा। अत्र आदौ श्रीभाष्यकारैः एवं वस्तुनिर्देशात्मकम् एवं इष्टदेवतास्तुतिरूपमपि मङ्गलमत्र क्रियते अखिलेति। अत्र खिलशब्दार्थस्तावत् ब्रह्मणः सृष्टिविषयी सृष्ट्यादि व्यापार अविषयः खिलशब्दार्थः। नात्र खिलम् इति अखिलम् इति। अत्र प्रश्नः किमर्थम् अत्र व्यतिरेकमुखेन किमर्थम् उक्तमस्ति चेत् यदि अन्वयमुखेन उच्यते चेत् प्रायिकत्वं तत्र स्यात्। अतः अन्निरासार्थं खिलशब्दस्य सृष्ट्यादि अविषयः इत्यर्थः अस्ति वा? अडियन् सृष्ट्यादि व्यापार अविषयः। सृष्ट्यादि व्यापार अविषयः खिलशब्दार्थः इति न मन्ये। अडियन् खिलशब्देन सृष्ट्यादि व्यापारः
केषुचिदेव भवति इति ज्ञायते अविषयोऽपि कश्चित् अस्ति इति तेन अर्थात् लभ्येत अडियन् अखिल खिल इत्युक्तौ अडियन् किञ्चित् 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 तथा वर्तते भगवत् सृष्ट्यादि व्यापार विषयः इति मम भाति अडियन् श्रुतप्रकाशिकायां तावत् तथैव अस्ति किमस्ति किल शब्दः ब्रह्मणो सृष्ट्यादि व्यापार अविषयभूतः किञ्चित् नास्ति इति अर्थः इति तत्र अस्ति इति फलितार्थः इति मन्ये अडियन् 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 अखिल इति कथनेन अयं विषयः फलितः भवेत् अडियन् अतः यदि अन्वयमुखेन उच्यते चेत् प्रायिकत्वं स्यात् अतः तन्निरासार्थं व्यतिरेकमुखेन अज्ञातं नास्ति किञ्चित् इतिवत् अनन्तरं हकार उपक्रमार्थं निखिल इति न उक्तिः अत्र उक्तमस्ति यतोहि आ इति भगवतो नारायणस्य प्रथमाभिधानम् इति उक्तत्वात् अनन्तरं भवति इति भुवनं कार्यवर्गः इति श्रुतप्रकाशिकायाम् उक्तमस्ति तत्र कश्चन विचारः क्रियते वस्तुतः भुवनशब्दः भूसु धू भ्रस्जिभ्यश्छन्दसि इति उणादिसूत्रेण एतेभ्यः धातुभ्यः क्युन् इति प्रत्यये कृते तत्र भू अन इति जाते तत्र अचिष्णु धातु ब्रुवाङ् योर्यङ् उलङ्गौ इति सूत्रेण उलङ्गादेशे भुवनम् इति सिद्ध्यति अयं तु छान्दसः प्रयोगः भुवनम् इति अनन्तरं सुशब्दात् सुवनो सुवन आदित्यः धवनो वह्निः इत्यादि रूपाणि तत्र सिद्ध्यन्ति तर्हि कथं भुवनशब्दस्य लोके प्रयोगः इति तत्र शङ्का क्रियते तर्हि तत्र उच्यते वा भुवनम् इति समासस्वर प्रकरणे भुवनशब्दस्य ऐश्वर्यवाचिनि पतिशब्दे उत्तरपदे तत्र पूर्वपद प्रकृतिकस्वरः भवति इति तत्र विकल्पेन पूर्वपद प्रकृतिकस्वरः भवति इति तत्र निर्दिष्टमस्ति एवं तत्रैव तर्हि भुवनपतिरादित्यः इति कथं सिद्ध्यति इति तत्र प्रश्नः कृतः अस्ति काशिकायां तत्र उक्तमस्ति उणादयो बहुलमिति बहुलग्रहणात् लोकेपि क्युन् प्रत्ययः भवति सिद्धो भवति तेन भूशब्दात् लोकेपि भुवनमिति रूपनिष्पत्तिः इति तत्र समाधानम् उक्तमस्ति तेन न काचित् आपत्तिः इति तर्हि भुवन भवति इति भुवनम् इति कार्यवर्गः तत् अत्र भुवनशब्दः भुवनशब्देन विपुलत कार्यविशेष एव अत्र स्वीक्रियते अतः रूढिशक्तस्वीकारात् तत्कारणस्य जगत्कारणस्य ब्रह्मणः कुलालादितः व्यावृत्तिः भवति इति कृत्वा अनन्तरम् अखिल भुवन जन्म स्थेम भंगादि लीले इत्यत्र जन्म इत्युक्ते सृष्टिः स्वीक्रियते एवं स्थेम शब्देन स्थितिः अत्रापि कश्चन विचारः व्याकरणविचारः क्रियते वस्तुतः पृथ्वादिभ्य इमनिज्वा इति सूत्रेण इमनिजि कृते गरिमा लघिमा इत्यादि रूपाणि सिद्ध्यन्ति तद्वत् स्था धातुः अपि इमनिजि कृते स्थेमा इति भवेत् स्थेमन् शब्दस्य निष्पत्तिः परन्तु पृथ्वादिगणे स्था धातोः पाठः नास्ति अस्तु यदि स्था धातोः पाठः नास्ति चेदपि तत्र जनिमृङ्भ्याम् इमनिन् इति सूत्रेण उणादिसूत्रेण जनि धातोः मृङ् धातोः इमनिन् प्रत्ययः विहितः अस्ति येन जनिमा एवं मरिमा इति रूपाणि रूपे सिद्ध्यतः तर्हि तथा बहुलग्रहणात् स्था धातोः अपि इमनित् सिद्ध्यतु नाम इति तत्र प्रश्नः बहुलग्रहणात् छन्दसि विहितानां प्रयोगानां लोके वा अर्थान्तरे वा ग्रहणं सिद्ध्यति परन्तु मृङ्जनिभ्यामेव जनिमृङ्भ्यामेव विहितः इमनिन् प्रत्ययः स्था धातोः न स्यात् इति तत्र पुनः आपत्तिः दर्शिता तदानीं तत्र वस्तुतः वाधूरवीरराघवाचार्यवर्यैः तत्र ग्रन्थे तद्धिताः इत्यत्र बहुवचन निर्देशात् तत्र स्थिर शब्दादपि इमनिच् प्रत्यय सिद्धिः इति तैः तत्र लिखितमस्ति परन्तु तत्र न च रघुनाथाचार्यस्वामिनां टिप्पण्यां तत्रैव ग्रन्थे टिप्पण्यां
तत्र बहुलग्रहणस्य अपेक्षा नास्ति। ग्रहण सामर्थ्यात् स्थिरशब्दात् इमनिच् प्रत्यय सिद्धि कर्तव्या इति अपेक्षा नास्ति। वस्तुतः पृथ्व्यादिभ्य इमेज्वा इत्यस्मात् उत्तरसूत्रमेव वर्णदृढादिभ्यश्यै च इति सूत्रम्। वर्णवाचिभ्यः एवं दृढादिगणपठितेभ्यः शब्देभ्यः भावार्थे भावे वक्तव्ये शै प्रत्ययः भवति। एवं चकारात् इमनिच् अपि तत्र विधीयते। अतः दृढादिगणे स्थिरशब्दः पठितः अस्ति। तत्र स्थिरशब्दस्यापि एवं निष्पत्तिः भवति। अजिर शिशिर शिथिल स्थिर स्थिर स्थविर खदिराः इति सूत्रेण तत्र स्थाधातोः किरच् प्रत्ययः विधीयते। किरच् प्रत्ययस्य कित्वात् आतो लोप इति च इति सूत्रेण स्थाधातोः आकारस्य लोपे स्थिर स्थिर इति शब्दः जायते। तत्र स्थिरधातोः इमनिच् प्रत्ययः विहितः। तर्हि स्थिरधातोः साक्षात् इमनिचि कृते स्थिरिमा इति भवति। परन्तु तत्रापि प्रियस्थिरस्फिरोरु बहुल गुरु वृद्ध स्थिरोरु बहुल गुरु वृद्ध तृप्र दीर्घ वृन्दारकाणां प्रस्थस्फ वर्बंहि गुर्वर्षि त्रब्द्राघि वृन्दाः इति सूत्रेण प्रियशब्दस्य प्र आदेशः स्थिरशब्दस्य स्थ आदेशः भवति। अकारान्तः आदेशः स्थ आदेशः भवति। एवम् आदेशे कृते स्थ इमनिच्। वस्तुतः इदं सूत्रम् इष्टे मेयस्सु प्रवर्तते। एते आदेशाः इष्टन् प्रत्यये इमनिच् प्रत्यये इयसुन् प्रत्यये परे च। अतः अत्र इमनिच् प्रत्ययस्यापि सम्पर्कः अस्ति इति कृत्वा इमनिच् प्रत्यये परे स्थिरशब्दस्य स्थ इति अकारान्तः आदेशः। अत्र पुनः प्रश्नः जायते। स्थ इति आदेशानन्तरम् इमनिचि कृते अत्र टेः इति सूत्रेण टिलोपे कृते स्थिरिमा इति भवेत् खलु, स्थिमा इति भवेत् खलु, स्थेमा इति रूपनिष्पत्तिः कथम् इति अत्र तर्हि तत्र असिद्धवत्राभात् इति आभीयाधिकारे पठितम् इदं सूत्रम्। अत्र टेः इति सूत्रस्य क्रमः भवति षष्ठाध्यायस्य चतुर्थपादस्य 55-100तमं सूत्रम्। एवं प्रियस्थिरस्थिर इति सूत्रेण ये आदेशाः विहिताः तस्य सूत्रस्य संख्या भवति षष्ठाध्यायस्य चतुर्थपादस्य 57-100तमं सूत्रम्। अतः इदम् उत्तरसूत्रं भवति। एवं उभयोः सूत्रयोः उभयोः कार्ययोः निमित्तं समानं, समानाश्रयं कार्यं भवति। अतः समानाश्रये कार्ये आभीये कार्ये कर्तव्ये उत्तरसूत्रेण यत् कृतं क्रियमाणे कार्ये पूर्वम् असिद्धं भवति इति तस्य अर्थः असिद्धवत्राभात्। अतः तिलोपोपि समानाश्रयं कार्यम् एवं इमनिचि प्रत्ययं निमित्तीकृत्य स्थादेशोपि। अतः स्थादेशे कृते तिलोपः तत्र वार्यते, तिलोपः न भवति, असिद्धो भवति। एवं स्था इति अकारोच्चारण सामर्थ्यादपि तत्र टिलोपः न भवति। अतः स्था इमनिचि इति स्थिते तत्र गुणे कृते स्थेमन् इति शब्दनिष्पत्तिः। वस्तुतः स्थिरशब्दः निश्चलपर्यायः, निश्चल इति अर्थं बोधयति। अतः तस्य भावः स्थेमा निश्चलम् इति। परन्तु अत्र जन्म भंग इत्याभ्यां संदंशाभ्यां मध्ये पतितत्वात् स्थेमशब्दस्य स्थितिः नाम रक्षणम् इत्येव तत्र अर्थः स्वीकर्तव्यः इति व्याख्याकाराणाम् आशयः। अखिलभुवनजन्म स्थेम भंगादिलीले अत्र आदिशब्देन वस्तुतः यद्यपि मोक्षस्यापि लयान्तर्भावत्वात् अन्तर्भावित्वात् अत्र मोक्षस्यापि ग्रहणं शक्यते इति चेत् न शास्त्रस्य परमप्रयोजनं मोक्षम् इति कृत्वा तस्य अत्र ग्रहणं नास्ति इति उक्तमस्ति। तर्हि आदिशब्देन अन्तः आदिशब्देन अन्तःप्रवेशन नियमनादिकम् अत्र स्वीक्रियते। अडियन् अन्तःप्रवेश नियमनादिः स्वीक्रियते, पुनः अत्र आदिशब्दः धारणं वक्तुं शक्यते। आम् आम् धारणं वक्तुं शक्यते।
भुवनजन्म अडियन् अन्यः कश्चन विषयः सर्वशब्दस्य सकलशब्दस्य एतेषां प्रायिकत्वम् इति उक्तं तत्र किञ्चित् पद्यते मया पञ्चलक्षण्यां चतुर्थलक्षणे साकल्य विचारः वर्तते तत्र साकल्यं नाम अनेकत्वे सति अशेषत्वम् इति व्याख्यानं कृतमस्ति तत्र अनेकत्वे सति अनेकत्वे सति अशेषत्वम् अनेकत्वे सति अशेषत्वम् इति पञ्चलक्षण्यां चतुर्थलक्षण व्याख्याने एवमपि कृतमस्ति अन्यदपि वर्तते तत्र कलाः एकदेशः सकलाः सर्वेषाम् एकदेशानां समावेशः सिद्धः इति एवमपि उक्तमस्ति तत्र प्रायिकत्व निवारणार्थम् एवं व्याख्यानं कृतं वा इति जिज्ञासा वर्तते आचार्याणां सकाशे अखिल इत्यत्र अखिल सकलशब्दस्य अखिल इत्यत्र अखिल इत्यत्र प्रायिकत्वं नास्ति निषेधहेत्वात् सकलशब्दस्यापि प्रायिकत्ववारणार्थम् एवं व्याख्यानं कृतं वा पञ्चलक्षण्याम् इति मम प्रश्नः पञ्चलक्षण्याम् एवं सत्यम् अनेकत्वे सति अशेषत्वम् इत्युक्तमस्ति अनेकत्वम् इत्युक्तौ केषुचिदेव भविष्यति कदाचित् अतः अशेषत्वं व्यापकत्वरूपम् व्यापकत्वम् एव उच्यते चेत् कुत्रचित् व्यापकत्वम् एव उच्यतां चेत् एकव्यक्तिस्थलेपि व्यापकत्वं भवति अतः अनेकत्वम् इत्युक्तम् अनेकत्वं तु संख्याकृतं वर्तते अनेकत्वं तावत् उभयादि द्वित्वादि व्यापकं वस्तुद्वये वस्तुत्रये वस्तुचतुष्टये च अनेकत्वं भवति तथापि सर्वेषु तत्र वक्तव्यमिति इत्यर्थम् अशेषत्वम् इति उक्तमस्ति अत्र सकलशब्दोऽपि तथैव कलानां भवद्भिरुक्तं किल एकदेशः तत्र सकल इत्युक्तौ सर्वाभिः कलाभिः युक्तः प्रायिकत्ववारणार्थम् एवं व्याख्यानं कृतमस्ति इति एवं व्याख्यानं एकदेशवारणार्थम् अनन्तरं लीलाशब्दः अशेषत्वम् अर्थः इति स्वीकृतश्चेत् तर्हि केवलं मङ्गलार्थमेव अखिल इत्युक्तं न तु सकल इति तत्र केवलं मङ्गलार्थमेव अखिलम् इति स्वीकार्यं वा अशेषत्वम् इति कथने दोषः वस्तुतः नास्ति अशेषत्वम् इति कथने वस्तुतः दोषः नास्ति अनेकत्वं वक्तव्यमिति निर्बन्धो नास्ति परन्तु अशेषत्वं किं भवति अशेषत्वमेव वक्तुं शक्यते चिन्ता नास्ति तर्हि सकलशब्दत्यागे सकलादिशब्दत्यागे अन्वयमुखेन किमर्थं नोक्तं चेत् मङ्गलार्थमेव नोक्तम् इति वक्तव्यम् एवं तत्तु निखिल इति कथनापेक्षया अखिल इति कुतः उक्तम् इति प्रश्नः वस्तुतः तत्र मङ्गलार्थ आकारस्य यद्यपि मङ्गलवाचकत्व शतियोगः अस्ति परन्तु अत्र विवक्षा नास्ति तत्र निखिल इति कथनापेक्षया अखिल इति कथनस्य कारणं तेन उक्तं किल भगवतो नारायणस्य अभिधानम् परन्तु विवक्षा तु नास्ति आचार्य तत्र विवक्षा नास्ति परन्तु तत्र तत्त्वटीकायाम् इदमपि उक्तमस्ति अकारस्य प्रयोगः कुतः कृतः चेत् तत्र युष्मदस्पत् प्रत्ययगोचरयोः इत्यस्ति वा शाङ्करभाष्ये यकारेण आरम्भः कृतः यकारस्य देवता अग्निः अकारस्य देवता तु विष्णु भवति इति कृत्वा तत्र मङ्गलारम्भोऽपि भवति इति उक्तमस्ति अनन्तरं लीलाशब्दार्थः लीलाशब्दार्थस्तावत् भगवतः अप्रमेयत्व अनितर प्रयोज्यत्व एवं स्वेच्छाचेष्टादिरूपः तत्र अर्थः भवति
यथा महाभारते अप्रमेयो अप्रयोज्यः यत्र कामगमो वशी मोदते भगवान् भूतैः बालः क्रीडनकैरिव इति यथा उक्तमस्ति तत्र अप्रमेयत्वं नाम परिपूर्णत्वम्। आचार्यैः उक्तं तत्पटीकायां खण्डिका वर्तते अकारोपक्रमश्च अस्मिन् मङ्गलत्व अभिसन्धितः निःशेषत्वं तु सुगमं निखिलेत्यपि भाषिते इति कारिका वर्तते। मंगलार्थम् अकारार्थम् इति आचार्यैः तत्रापेक्षया सकलशब्द तत्तुटीकायाम् इदमपि स्यात्। तत्तुटीकायां तत्र युष्मदस्मद् इत्यत्र तदपि उक्तं स्यात्। एवमत्र एवमत्र बालदृष्टान्तेन राज्ञां पणबन्धादिरूप क्रीडा व्यावर्त्यते। अत्र वस्तुतः लीला शब्दार्थः तावत् प्रयोजकव्यापार एव खलु। तर्हि प्रयोजकव्यापारभूत संहारे नाम प्रलये तावत् तत् अन्वेति लीला पदार्थः, परन्तु जन्मस्थित्योः कथं तत्र प्रयोज्यव्यापारः तत्र कथम् अन्वेति इति चेत् तत्र बहुस्यां प्रजायेति श्रुतिः तत्र प्रदर्श्यते। अतः प्रयोजकव्यापारवत् प्रयोज्यव्यापारस्यापि लीलाशब्देन संग्रहः कृतः अस्ति, येन भगवतः उपादानत्वं निमित्तत्वम् उभयमपि अत्र द्योत्यते इति तत्र एवम्। अनन्तरम् एवं रूपेण अध्यायद्विकस्य संक्षेपतः जगत्कारणत्वादिकम् उक्त्वा अनन्तरं तत्र समाश्रयणीयता प्रतिपत्त्यर्थं भगवतः सौलभ्यम् इत्यादिकम् अत्र संक्षेपेण उच्यते। विनत विविधभूतव्रात रक्षैकदीक्षे इति। तत्र विनताः विशेषेण नताः प्रहीभूताः विनताः इति। तत्र न्यास उपासनादि नाना विद्यानिष्ठाः तत्र विवक्षिताः विनतशब्देन। वैविध्यं च सूत्रकारैः उक्तरीत्या तत्र तदुपर्यपि बादरायणः ऊर्ध्वरेतस्सु च इत्यादि रूपेण देव मनुष्यत्वादिभेदेन एवं वर्णाश्रमादिभेदेन च वैविध्यं तत्र विवक्षितं। विनत विविध भूताः भवन्ति इति भूताः तत्रापि भगवज्ञानेन लब्धसत्ताकाः इति तत्र उक्तमस्ति। भूतशब्दस्य अर्थः भूतानां व्रातः भूतव्रातः समूहः। अत्र वस्तुतः भूतानाम् इति बहुवचनेनैव तत्र भूतसमूहः इति सिद्धे पुनः व्रातशब्दः व्यर्थः खलु इति प्रश्नः। अत एव तत्र व्रातशब्दस्य वैयर्थ्यापत्तिं वारणाय तत्र भूतानां सम्बन्धी व्रातः इति अर्थः कृतः अस्ति। तेन व्रातशब्दस्य वैयर्थ्यं न भवति इति। तर्हि तत्र पुनः एवं शङ्का क्रियते, ननु निर्दिष्ट अनतिरिक्तार्थ एव समुदायार्थः भवति खलु, यथा ब्राह्मणसमाजः इतिवत्। तर्हि अत्र षष्ठ्यन्तनिर्दिष्ट अतिरिक्तार्थ एव समुदायः इति उच्यते इति चेत् तत्र अतिरिक्त समुदायः उच्यते। षष्ठ्यन्तनिर्दिष्ट अनतिरिक्तः वस्तुतः समुदायः भवेत् इति आशयः। भूतानां व्रातः इत्यत्र तथैव भवति किल। भूतानां व्रातः इत्यत्र भूतसम्बन्धी व्रातः नाम आश्रिताः ये भूताः तत्सम्बन्धिनां समूहः इति। अतः तत्र एवं प्रमाणमपि कुले जातः पशुर्मनुष्यपक्षी वा ये च वैष्णव संशयाः तद्विष्णोः परमपदम् इत्यादि प्रमाणोक्तरीत्या। अतः तर्हि तथा तु नियमः नास्ति। कदाचित् षष्ठ्यन्तनिर्दिष्ट अतिरिक्तस्यापि दर्शनात् समूह दर्शनात् कथम् इत्येतत् राज्ञां समूह राजसमूहः राजपरिषद् इत्यादिवत् राजपरिषद् इति वदेत्। तर्हि
समुदायः षष्ठ्यन्तनिर्दिष्ट अतिरिक्तो वा अनतिरिक्तो वा अयं विषयस्तावत् प्रमाणान्तरावशयः तत्र केवल षष्ठ्या एव तद् निर्धारणं कर्तुं न शक्यते। अनन्तरं सम्बन्धमात्रे एव षष्ठ्याः प्रवृत्तिः भवति शेषषष्ठ्याः इति कृत्वा तत्र एवं समाहितमस्ति। विरतविधभूतव्रात रक्षैकदीक्षे तर्हि व्रातरक्षायाम् एकदीक्षः तर्हि तत्र एकदीक्षः इत्युक्ते प्रधानदीक्षः। किं नाम प्राधान्यम् इति चेत् स्वसत्तायाः अपि आश्रित संरक्षण संकल्प निर्वर्तनमेव यस्य मुख्यं भवति, अभिमतं भवति, तदेव प्राधान्यं। यथा तत्र रामायणे सकृदेव प्रपन्नोऽस्मि इति चेत् अभयं सर्वभूतेभ्यो ददाम्येतद् व्रतं मम इति भगवतः व्रतम् इदं रक्षणम् आश्रितरक्षणं भगवतः व्रतम् इति कृत्वा सः व्रती भवति। रक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे श्रुतिशिरसि विदीप्ते तर्हि श्रुतीनां शिरांसि इत्युक्ते मन्त्रभागः ब्राह्मणभागः उपनिषदः भागाः उपनिषदः श्रुतिशिरसि विदीप्ते इति चेत् तत्र अर्थद्वयं किञ्चित् अस्ति। रक्षैकदीक्षे इत्यत्र तत्त्वटीकायां रक्षायाम् एका दीक्षा यस्य इति व्यतिकरण बहुव्रीहिः इति व्याख्यातमस्ति। भवतः तदेव उक्तं भगिनि, एका दीक्षा प्रधानदीक्षा वाक्यम् एवं तत्र वर्तते इति मया स्मार्यते। दीक्षा व्यतिकरण बहुव्रीहिः इति वर्तते। रक्षायाम् एका दीक्षा इति विनत शब्दस्थले विनतः विशेषेण नतः ब्रह्मणि श्रीनिवासे श्रुतिशिरसि विदीप्ते अत्र एवम् अर्थः उक्तः अस्ति। श्रुतेः पूर्वभागे तावत् अग्न्यादिरूपेण यद्यपि भगवान् एव प्रतिपाद्यः परन्तु सद्वारकतया तत्र भगवान् प्रतिपादितः। एवं तदेव स एव विषयः उपनिषत्सु तदेव अग्निः इत्यादिभिः वाक्यैः भगवान् एव प्रतिपाद्यते इति तत्र विशेषतः ज्ञायते। अतः तत्र सामान्यतः भगवान् दीप्तः, अत्र उपनिषत्सु विदीप्तः इति एकः अर्थः। अथवा तत्र पूर्वभागे सामान्यतः दुःखनिवृत्त्यर्थम् अल्प अस्थिररूप स्वर्गादिफलं तत्र उक्तमस्ति, अतः तत् दीप्तं। परन्तु उपनिषत्सु तावत् स्थिर निरतिशय आनन्दरूप ब्रह्म स्थिरं फलरूपेण संसार निवृत्तिरूप स्थिरफलरूपेण तत्र उक्तमस्ति इति कृत्वा विदीप्तम् इति एवं वा अर्थः तत्र उक्तः अस्ति। अतः श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे ब्रह्मणि अत्र ब्रह्मशब्दः औपनिषदानां सदादिशब्दानां सामान्य शब्दरूपेण ग्रहणमिति वक्तुमेव अत्र ब्रह्मणि इति उक्तमस्ति। अनन्तरं श्रीनिवासे पदं तावत् विशेषपदं भवति। अत्र छागो वा मन्त्रवर्णात् इति सूत्रोक्तिन्यायः पशुना यजेत इति वाक्यमस्ति। अनन्तरं छागस्य पायामेधसः इति तत्र अपरं वाक्यमस्ति। अतः सामान्यतः प्रयुक्तः शब्दः शब्दे सति तत्र विशेषे एव तस्य अर्थः पर्यवस्यति इति अयं न्यायः वदति। अतः छागपशुन्यायेन अत्र ब्रह्मशब्दः नारायणः श्रियःपत्रेव इति तत्र अर्थः। ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् क्षेमुषी। अत्र मम संशयः, छागपशुन्यायः इति उच्यते चेत् तर्हि ब्रह्मशब्दस्य श्रीनिवास व्यतिरिक्तोऽपि अर्थः, श्रीनिवासोऽपि अर्थः। आं सत्यं, श्रीनिवासे इत्युक्तत्वात् ब्रह्म इत्यनेन श्रीनिवासे विवक्ष्यते इति भवति। परन्तु ब्रह्मशब्दस्य अस्माकं सिद्धान्ते श्रीनिवास व्यतिरिक्तार्थकत्वम् अङ्गीक्रियते वा इति
आम् अस्ति संशयः। ब्रह्मशब्दः भवान् प्रकृतौ अपि एवं जीवात्मनि अपि ब्रह्मशब्दस्य प्रयोगः दृश्यते। स्वयम् उक्त ब्रह्म इति केवलं प्रयुक्तं चेदेव प्रधानतः ब्रह्मैव तत्र भवितुमर्हति। यदि प्रकरणवशात् तस्य अर्थस्य संकोचः कार्यः, अन्यथा मुख्यार्थः ब्रह्मैव परब्रह्मैव इति उक्तं। तावद्दूरं न, परस्मिन् इति तत्रापि अस्ति। परस्मिन् इत्यपि अस्ति। आम्, परस्मिन् तावत् सापेक्षिकं भवति, अतः एतस्मादपि परम् अन्यत् किञ्चित् स्यात्, अतः परस्मिन् इति पदेनापि व्यावर्तयितुं न शक्यते, अतः श्रीनिवासे इत्येव पदं तत्र व्यावर्तकं भवति। निरपेक्षया परं भवति परब्रह्म, सत्यं। सापेक्षतया परत्वं तावत् अन्येषु अपि अस्ति, परत्वम् अस्मिन्नेव अस्ति। अथवा विशेषपदमात्र प्रयुक्तश्चेत् अलं खलु। श्रीनिवासपदमात्रमे अलम् एव अलं, परस्मिन् ब्रह्मणि इति मास्तु। तर्हि उपनिषत्सु ब्रह्मादिशब्दाः, ब्रह्म सदादिशब्दाः प्रयुक्ताः, तत्र पुनः कदाचित् परमाणु वा नो चेत् प्रकृतिः वा नो चेत् जीवो वा इति पुनः तत्र संशयः स्यात्। तत्र उपनिषत्सु ब्रह्मशब्दे विचारः नास्ति। सत् अव्याकृत आत्मा प्रभृति शब्दा एव तत्र विचार्यन्ते। सामान्यबुद्धिजनकाश्च सदादिशब्दाः इत्येव उक्तमस्ति। तत्र ब्रह्मशब्दः नास्ति इति मन्ये। परस्मिन् ब्रह्मणि इत्युक्तावेव परब्रह्म लब्धं। बृहि वृद्धौ धातुः निरतिशय बृहत्वमेव, अतएव भाष्यकारेण ब्रह्मशब्देन स्वभावतः निरस्तनिकपुरुषावधिकाशसंख्यानुगुणः पुरुषोत्तमोऽभिधीयते इत्युक्तं। तर्हि ब्रह्मशब्दः पुरुषोत्तमवाचकः। तर्हि तदनन्तरं स एव विशेषशब्दः किल। तर्हि श्रीनिवासशब्दः विशेषशब्दः इति कथम्? तथैव तत्र अक्षद्वयम् अस्ति इति आचार्यैः कालक्षेपे उक्तमस्ति। ब्रह्मशब्दः विशेष्यम् एवं श्रीनिवासशब्दः विशेषणम् इति एकः पक्षः, ब्रह्मशब्दः विशेषणम् एवं श्रीनिवासशब्दः विशेष्यम् इति अपरः पक्षः अस्ति इति। श्रुतप्रकाशिकायां किम् उक्तं? श्रुतप्रकाशिकायां छागपशुन्यायेनैव तत्र निर्णयः कृतः अस्ति। श्रुतप्रकाशिकायां निर्णयः कृतः। ब्रह्मशब्दः सामान्यशब्दः इति केचन आचार्याः तद् अनुवर्तन्ते च। कथम् इति चेत् शेमुषी भक्तिरूपा इत्यस्ति। सेमुषी इति सामान्यशब्दः, भक्तिरूपा इति विशेषशब्दः इति। एवञ्च शेमुषी इति विशेष्यं, भक्तिरूपे इति विशेषणम्। तद्वत् ब्रह्मशब्दः विशेष्यं, विशेष्यः, श्रीनिवासशब्दः विशेषणम् इति। परन्तु आचार्याणाम् अभिप्रायः तथा नास्ति। तत्र अस्मदाचार्याणाम् अभिप्रायस्तु ब्रह्मशब्देनैव विशेषः लभ्यते। ब्रह्मशब्देनैव विशेषो लभ्यते। तर्हि श्रीनिवासशब्दः किं करोति? श्रीनिवासशब्दः लिङ्गं भवति। सः श्रीनिवासः श्रेयपतिः इति पुस्तकं मम सविधे अत्र न दृश्यते। तस्य सविधे भवति, सुदर्शनस्य सविधे। ऋतप्रकाशायामपि श्रीनिवासशब्देन पाशुपदादि विपदासवा इत्येव वर्तते। पाशुपदादि व्यावृत्तिः इत्युक्तमस्ति। अतः श्रीनिवासत्वं स्वामियोட अभिप्रायம்னா श्रीनिवास ब्रह्मणि परब्रह्मणि श्रीनिवासे परस्मिन् சொன்னதால பரபிரம்மன்னு சொன்ன அப்புறம் விசேஷமே भगवान् अडियन्
तत्त्वटीकायां श्रीनिवासपदेनात्र निर्विशङ्कार्थवाचिना इति एकं कारिका अस्ति। தேவனுடைய முகத்தை கொஞ்சம் காமிக்கலாம், முகத்தை கொஞ்சம் காமிக்கலாம். ஸ்ரீனிவாச சப்தேனாபி நிர்விசங்கத்வவாச்சி, சங்கா நிவர்த்தி அர்த்தம்னு இருக்கு, स्पष्ट प्रतिपत्ति ஸ்பஷ்ட பிரதிபக்தி அர்த்தம் இருக்கு. சுதர்சன சுவாமியோட விருத்தி புஸ்தகத்துல இருக்கு பார்ப்பா, तत्त्वटीके புஸ்தகத்திற்கு ஆரம்பத்தில் पुस्तकं मम सविधे अस्ति। அதுல பின்னாடி இருக்கும் அனுபந்தத்தில் இருக்கும். अनुबन्धे अखिलेत्यादिना अखिलभुवनानां जन्मोत्पत्तिः केचित् ब्रह्मशब्देन सामान्यतः सर्वेषाम् अभिधानप्रोक्तौ विशेषे पर्यवसानः श्रीनिवास इति इत्यारभ्यते। அதுக்கு மேல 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 அதுக்கு மேல படி. एवञ्च ब्रह्मशब्देन श्रीनिवासरूप परब्रह्मैव विवक्षितं छागपशून्यायात् इत्याचक्षते तन्न स्वरसम्। उत्तरत्र भाष्यकारैः ब्रह्मशब्देनैव पुरुषोत्तमः अभिधीयते इति वक्ष्यमाणतया ब्रह्मशब्दस्य विशेषशब्दत्वात् विशेषशब्दान्तरानुसरण वैफल्यात् ननु இன்னொரு ஸ்ரீனிவாசன் சப்தம் வேண்டியதில்லை, பிரம்ம சப்தமே போறோம், ஸ்ரீனிவாச சப்தம் வேண்டியதில்லை. एकमेव पदं மேல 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 அதுக்கு மேல மேல विशेष धर्मावच्छिन्न वाचक शब्दः विशेष शब्दः, सामान्य धर्मावच्छिन्न वाचक शब्दः सामान्य शब्दः इति नोच्यते। येन उक्त दोषः स्यात्, अपि तु यस्य शक्त्या लक्षणया वा अनेकत्र प्रयोगः स सामान्य शब्दः, एकत्रैव प्रयुज्यमानः विशेष शब्दः इति विभाग संभवात् पद श्रीनिवास सामान्य विशेष भावः इति चेत् न பிரம்ம சப்தமானது விசேஷ தர்மாவச்சின்ன வாச்சகமா இருந்தாலும் விசேஷ தர்மः நிரதிசய பிருகத்துவம், நிரதிசய பிருகத்துவ ரூப விசேஷ தர்மாவச்சின்ன வாச்சகமா இருந்தாலும் அது சாமானிய சப்தம் தான். ஏன்னா பிரம்ம சப்தத்துக்கு லட்சணையா வேற ஒரு கவுனியா வேற ஒரு இடத்துல பிரயோகம் இருக்கு. அப்படின்னு சொன்னா பிரம்ம சப்தம் சாமானிய சப்தம் தானே அப்படின்னு மேல கேட்கிறார். அதுக்கு சமாதானம் என்ன? इति चेत् न हन्त भवत्पक्ष समर्थनाय न्याय एव औपचारिकतया नीयते। सेमुषी इत्यनेन अवळान इरुक्कु, अदुक्कु सेमुषी इत्यनेन बुद्ध्यन्तर व्यावर्तनाय भक्ति रूपा इत्युक्तं மேல போயிட்டு அந்த சேமுஷி பக்தி ரூபான்ற இடத்துல சாமானிய விசேஷ நியாயம் கிடைக்கும். இங்க சாமானிய விசேஷ நியாயம் சுவாமி ஒத்துக்கல. இங்க தர்க்கடீக்கையில நிறைய பிரதிபாதனம் பண்ணிருக்க. ஆகாசாதிகரணே சதாதி சப்தாக சாதாரணாகாராக இத்யுக்தம் அப்படின்னு சொல்லி ஆரம்பிச்சு ஆரம்பணாதிகரணே சத் பிரம்ம சப்தாஸ்து துல்ய பிரகரணஸ்தாக தத் துல்ய பிரகரணஸ்தேன நாராயண சப்தேன விசேஷிதாக இது தத்திர உச்சத்தை நிறைய அதிகரணங்கள் எடுத்து வந்து கடைசியில சொல்லும் போது இந்த இதுல ததாச்ச பிரம்மணி इति सामान्य शब्दः श्रीनिवासे इति विशेष शब्दः इति व्याख्यानेषु एवं गतिः। तथा अत्र साधारण्य आरोहेण श्रीनिवास इति विशेष निष्कर्षः स्यात्। यद्वा ब्रह्मशब्दस्य एकरूढी अनुरुध्यैव तदेव श्रीनिवासशब्देन विशेष्यते। या सर्वैः आश्रियते सा च तदाश्रया इति।
अत एव अत्र शाकपशुन्यायः विपरीतः न इत्येवं वर्गे शाकपशुन्यायः उत्तम प्रकारः अन्यथा चतुर्मुखादिषु अपि संख्येत इति देवतान्त्रस्य बहुत्र ब्रह्मशब्दः प्रयुक्तः इति शाकपशुन्यायं தான் பிராச்சீன வியாக்கியானத்துல இருக்கு சரி सेमुषी भक्तिरूपा इति अत्र अखिलभुवनजन्मस्थेम भङ्गादिलीले इति पदेन युगपत् उपादानकारणत्वम् एवं निमित्तकारणत्वम् अनभ्युपगच्छन्तः भाट्टप्राभाकरादीनां विदासः क्रियते। अनन्तरं विनत विविध इत्यादि पदैः तत्र जीवानां परस्परं भेदः एवं जीवस्य ब्रह्मणो च भेदम् अनभ्युपगच्छन्तः तत्र विदस्यन्ते। अनन्तरं श्रीनिवासादिशब्देन पाशुपदादिमतानां विदासः श्रुतिशिरसि इति पदेन वेदबाह्यानां चार्वाकादीनां विदासः क्रियते। अनन्तरं शेमुषी भक्तिरूपा इत्यनेन वाक्यार्थज्ञान वाक्यार्थज्ञानैक उपायवादिनां विदासः क्रियते। अनेन अत्र एका पङ्क्तिः अस्ति कर्मसमुच्चय ज्ञानवादिनां विदासः इति तत् शेमुषी भक्तिरूपा इत्यनेन ज्ञानस्यैव मोक्षसाधनत्वम् उच्यते। कर्मणः अत्र तु सहकारित्वं न स्वीक्रियते। कर्मक सहकारित्वम् ஒத்துக்கல நம்ம சித்தாந்தத்தில் कर्म வந்து சன்னிபத்தியோபகாரகம் तथा के वदन्ति कर्म समुच्चय ज्ञान उपायवादिनः के इति यादव प्रकाशर भास्कर कर्म समुच्चितात् ज्ञानात् अपवर्गश्रुतेः இது லகுபூர்வக்ஷத்துல இருக்க அந்த வாக்கியம் कर्म समुच्चितात् ज्ञानात् अपवर्गश्रुतेः इति अहम् इत्युक्त्वा विरमामि। யாரா சொல்றாளா வேற யாரா சொல்றாளா किञ्चित् निवेदनमस्ति आचार्य। तत्र 8:00 कक्षा एका अस्ति मया पाठनीयमस्ति आज्ञा दीयते चेत् 8:00 करे इतोपि 12 मया तत्कृतन्यायविचारः इदानीं प्रस्तुतम्। वेदान्तवादावल्याम् अनन्ताचार्यैः तत्कृतन्यायविचारः कृतः तदनुसारेण अत्र उपस्थाप्यते। तत्कृतन्यायः इति यथा कर्तुरस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इत्येवं श्रुतिः तथा तं यथा यथा उपास्ते तथैव भवति इति च तदनुसारेण यः न्यायः सः तत्कृतन्यायः इति उच्यते। यथाकृतन्यायः इत्यपि क्वचित् व्यपदिश्यते। तत्र तत्कृतन्यायः न्यायः नाम नियमः व्याप्तिः व्याप्तिस्वरूपं प्रथमं सिद्धान्तरीत्या एवमेव विवक्षितम् इति उच्यते। तत् कथं लभ्यते इति तदनन्तरं निरूप्यते। अत्र व्याप्तिस्वरूपं यत्र देशविशेषावच्छिन्न ब्रह्म साक्षात्कार आत्मक मुक्तित्वं तत्र स्वजन्यत्व स्वान्यून अनतिरिक्त विषयकत्व उभय संबंधेन उपासना विशिष्टत्वम् इति एवं व्याप्तिः उच्यते। मुक्तिः नाम प्रकृतस्थल उपयोगाय मुक्तिः नाम ब्रह्म साक्षात्कारः वैकुण्ठे विद्यमान ब्रह्म साक्षात्कारः मुक्तिः इति। प्रकृतस्थले न मुक्ति शब्दार्थ विशिष्ट देशे ब्रह्म साक्षात्कारः तत्र उपासना जन्यत्वं तु अस्ति इति स्पष्टम्। उपासना अन्यून अनतिरिक्त विषयकत्वमपि अस्ति इति अनेन न्यायेन उच्यते। नाम उपासनवेलायां ब्रह्म यद्धर्म प्रकारतया उपासन विषयः आसीत् फलदशायां तद्धर्म प्रकारतया भवति तद्धर्म प्रकारतया अनुभूयते इति। यः कश्चन धर्मः त्यक्तः इति चेत् तत्तद्विद्यासु
कश्चन धर्मः न विहितः भवति, तद्धर्मप्रकारतया उपासनं न कृतं स्यात्, तर्हि तद्धर्मप्रकारतया न अनुभूयते इति एतद् अत्र अनन्ताचार्यैः विवक्षितं विवक्षिता व्याप्तिः। अत्र प्रश्नः शब्दात् श्रुतितः एतत् कथं लभ्यते इति। यतः यथा क्रतुरस्मिन् लोके पुरुषः भवति तथेतः प्रेत्य भवति इति श्रुतिः। अस्मिन् लोके पुरुषः यथा क्रतुर्भवति इतः प्रेत्य तथा भवति इति अन्वयः। यथा क्रतुर्भवति इत्यत्र यथा क्रतुः, तत्र क्रतुः इत्यनेन उपासनमुच्यते। यथा क्रतुः प्रथमं यत् शब्दः, तदनन्तरं थाल् प्रत्ययः, तेन प्रकारः उच्यते। तस्य प्रकारता सम्बन्धेन उपासने अन्वयः। यत् प्रकार प्रकारक उपासनावान् यदि यथा क्रतुः इति शब्दस्य अर्थः। यथा क्रतुर्भवति इति अस्ति, भूधातोः असाधारणधर्मः अर्थः, तिङ्गः आश्रयत्वमर्थः। घटः नीलः भवति इत्यादि स्थले घटः नीलः भवति नाम नीलवृत्ति असाधारणधर्माश्रयः घटः इति तत्र वाक्यार्थः। तद्वत् यथा क्रतुवृत्ति असाधारणधर्माश्रयः नाम यथा क्रतुः इत्यनेन यद्धर्मप्रकारक उपासना अभिन्न असाधारणधर्माश्रयः इति एवम् अर्थः लभ्यते। इतः प्रेत्य तथा भवति इत्युक्तं चेत् तथा भवति इति तावदेव श्रूयते। तर्हि तथा तद्धर्म तथा इत्यनेन तत् तदनन्तरं ताल् प्रत्ययेन पुनः स एव प्रकारः परामृश्यते। तर्हि तद्धर्माश्रयः तद्धर्माभिन्न असाधारणधर्माश्रयः इत्येवमेव श्रूयते। तथा च सत्यत्वप्रकारक उपासनवान् इति चेत् सत्यत्वम् अस्य भवति मोक्षदशायां। सत्यत्वप्रकारक ब्रह्मानुभववान् इति एतत् न लभ्यते श्रुतितः। किञ्च अयमेव अर्थः भवेत् इत्यत्र श्रुत्यन्तरमपि उपोद्घातं भवति, तथा उपोद्बलकं भवति। तद्यथा य एतमेवं विद्वान् चतुष्कलं पादं ब्रह्मणः प्रकाशवान् इत्युपासते, प्रकाशवान् अस्मिन् लोके भवति। एवम् अनन्तवान् इत्युपासते, अनन्तवान् अस्मिन् लोके भवति। अनन्तवान् इत्युपासते अनन्तवत्वप्रकारक उपासनाश्रयः, तर्हि अनन्तवत्वविशिष्टः भवति इत्येवमेव तत्र उक्तं। फलदशायां तथा अस्ति इति। तर्हि फलदशायाम् अत्र यः धर्मः अस्य उपासनाविषयः, उपासनायां प्रकारः, सः धर्मः अस्य भवति मुक्तस्य जीवस्य इति एतदेव लभ्यते। न च मुक्तस्य जीवस्य सः धर्मः कथं भवितुमर्हति। यतः यद्धर्मप्रकारक उपासनवान् नाम ब्रह्मणि विद्यमानः कश्चन धर्मः तत्र उच्यते। सः धर्मः जीवे भवितुं नार्हति जीवब्रह्मणोः भेदात्। ब्रह्मणि विद्यमानधर्मः ब्रह्मण्येव न तु जीवे इति चेत् यादृश धर्मप्रकारक उपासनावान् तादृशधर्माश्रयः भवति इति एतत् स्वीकार्यं। नाम यद्धर्मावच्छिन्न प्रकारताक उपासनावान् तद्धर्मावच्छिन्न आश्रयः इत्येवं नियमः वक्तव्यः। तत्रापि धर्मः इत्यनेन केचन धर्माः स्वीकार्याः इत्यपि नियमः वक्तव्यः। यतोहि धर्मः इत्यनेन यद्धर्मावच्छिन्न प्रकारताक उपासनावान् इत्यत्र धर्मः इत्यनेन जगत्कारणत्वं स्वीकृतं चेत् तथा उपासनाविषयः भवति ब्रह्म जगत्कारणत्वेन, तर्हि जगत्कारणतत्त्वावच्छिन्न प्रकारताक उपासनावान् सः भवति। परन्तु मोक्षदशायाम् अस्य जगत्कारणत्वं नास्ति, जगत्कारणतत्त्वावच्छिन्नाश्रयः न भवति जीवः इति चेत् तदर्थं ब्रह्म असाधारणधर्म व्यतिरिक्तधर्मः स्वीकार्यः यद्धर्मपदेन इति एवमपि नियमः निवेशनीयः। इतोपि प्रश्नः, हि उपासनमित्यनेन उद्गीथादि उपासनमपि भवति। अथ ये एवं मुख्यप्राणः उद्गीथम् उपासान् चक्रे इत्यादिरीत्या उद्गीथे मुख्यप्राणदृष्टिः क्रियते। तर्हि यद्धर्मावच्छिन्न प्रकारताक उपासनावान् नाम प्राणत्वत्वावच्छिन्न प्रकारताक उपासनावान् अयम्। अस्य तु प्राणत्वं न लभ्यते मोक्षदशायां फलदशायाम् इति पुनः व्याप्तिभङ्गः इति चेत् तर्हि एवम् उच्यताम्।
उपासना इत्यनेन यथार्थ उपासनं स्वीकार्यमिति तदर्थं कश्चन नियमः निवेश्यते। यद्धर्मावच्छिन्नवन्निष्ठविशेषता निरूपितत्वं प्रकारतायां नाम यद्धर्मावच्छिन्नवन्निष्ठविशेषता निरूपिता या यद्धर्मावच्छिन्न प्रकारता तादृश प्रकारता निरूपक उपासनावान्यः सः तद्धर्मावच्छिन्नाश्रयः इत्येवं वक्तव्यं चेत् तथापि धर्मः उद्गीतत्वम् इति उद्गीतत्वम् इति स्वीकर्तुं शक्यते। उद्गीतत्वावच्छिन्न प्रकाराक उपासनावान् अयं भवति। नाम उद्गीतः मुख्यप्राणः इत्येवम् अस्य उपासना दशायां चिन्तनम्। उद्गीतः मुख्यप्राणः इति मुख्यप्राणत्वं तावत् प्रकारतया भासते, उद्गीतत्वं तावत् धर्मितावच्छेदकतया भासते। तथा च धर्मितावच्छेदकं भवति, भासते इति न। धर्मितावच्छेदकं भवति। धर्मितावच्छेदकत्वमपि प्रकारताविशेषे एव इति कृत्वा उद्गीतत्वावच्छिन्नप्रकारताक उपासनावान् अयम्। अस्य उद्गीतत्वं च तत्र वर्तते उद्गीते इति कृत्वा पूर्वोक्तनियमेन वारणं नास्ति इति चेत् तर्हि ब्रह्म असाधारण धर्म व्यतिरिक्तत्वं यथा धर्मे उक्तं तस्य स्थाने विशेष्यवृत्ति असाधारण धर्म व्यतिरिक्तत्वम् इति निवेश्यताम्। उद्गीतस्य असाधारण धर्मः भवति उद्गीतत्वं। तर्हि तस्य सामान्यतः भ्रमे शुक्तित्वादिकं न भासते। दृष्टिविधौ तावत् तत्र आहार्यत्वात् धर्मितावच्छेदकज्ञानम् अस्ति एवं भेदः इति एवं दृष्ट्युपासनं भवति वा? मुखं प्रदर्शयतु। मुखं प्रदर्शनं कुर्वन्तु। मुखं सुदर्शनवदन् गीतोपासनं दृष्ट्युपासनं एवं रीत्या इदानीम् उपकूलविद्या अग्निविद्या वर्तते, अङ्गतया वर्तते, तदपि इदानीम् उपासकधनावच्छिन्नम् इति उच्यते चेत् तेषामपि उपकोशलविद्यायाम् अङ्गविद्या अग्निविद्या वर्तते। अग्निविद्या अङ्गतया लोकजीवति इत्यादि फलमस्ति। तद् दृष्टिविधिरेव उपकोशलविद्यायां यदि अग्निविद्या भवति किल, तत्रापि यदि अन्यत्र अग्निधर्माणाम् अनुसन्धानम् अस्ति चेत् दृष्टिविधिरेव। प्राणो ब्रह्म खं ब्रह्म इत्यस्ति। समाधानं वक्तव्यम्। एवं प्राणो ब्रह्म खं ब्रह्म इत्यस्ति किल, तत्सर्वं तु दृष्टिविधिरेव। उक्तपरिष्कारेण सर्वेषामपि दृष्टि उपासनानां विदासः भवति। तस्मिन् स्थले अयं न्यायः न प्रवर्तते इति फलति। इति एवमेव स्वीकार्यमिति चेत् तत्र उच्यते, नाम इदानीं यद्धर्मप्रकारक उपासना तद्धर्माश्रयः भवति इति एतत् अयं पक्षः समर्थितः, तदेव श्रुतितः लभ्यते इति चेत् तत्र उच्यते उक्तन्यायेन अयं धर्मः तत्र न प्रवर्तते इति उक्तं सङ्ग्रहेण वक्तुं शक्यते वा? न गृहीतं तेव अत्र निविष्टलं तावत् यद्धर्मावच्छिन्नवन्निष्ठविशेषता निरूपितत्वं प्रकारतायाम् इत्युक्तं। दृष्टिविधिः इति चेत् तादृश धर्मावच्छिन्नवन्निष्ठविशेषता निरूपितत्वं प्रकारतायां नास्ति। यतः विशेष्ये तावत् सः धर्मः नास्ति खलु। अविद्यमानधर्मः प्रकारतया भासते चेदेव दृष्टिविधिः।
एवं तर्हि तद्धर्मावच्छिन्नवन्निष्ठविशेषता निरूपितत्वं प्रकारतायां न भवति इति कृत्वा तस्य अभ्युदासः भवति। इति चेत् तत्र इदमुच्यते सत्यं ज्ञानम् अनन्तं ब्रह्म इति उक्तरीत्या सत्यत्वज्ञानत्वादयः सर्वत्र उपसंहार्याः इत्यपि उक्तं। तथा च ज्ञानत्वम् इदानीं प्रकारतया भासते सर्वासु अपि विद्यासु। ज्ञानत्वं नाम नित्य असङ्कुचित ज्ञानवत्वं। तर्हि इदं तावत् ब्रह्मणा न असाधारणधर्मः, यतः नित्यसूरिणामपि अस्ति। नित्य असङ्कुचित ज्ञानवत्वम् इति तावत् स्वीक्रियते चेत् तत् नित्यसूरिणामपि अस्ति। परन्तु मोक्षदशायाम् अयं नित्य असङ्कुचित ज्ञानाश्रयः न भवति इति कृत्वा व्याप्तिभङ्गः इदानीमपि तिष्ठति इति चेत् कुतः न भवति? कुतः न भवति इति चेत् नित्य असङ्कुचित ज्ञानवत्वम् इत्यनेन सङ्कोचाभावे नित्यत्वम् अपेक्षितं। कदाचिदपि अस्य ज्ञानसङ्कोचः नासीत् इति वक्तव्यं, मुक्तस्य तन्नास्ति इति कृत्वा नित्य असङ्कुचित ज्ञानवत्वं मोक्षदशायां नास्ति, उपासनदशायां ब्रह्म तथैव उपास्यते इति कृत्वा इदानीमपि व्याप्तिभङ्गः। इतोपि स्पष्टतया अनन्तत्वम् अस्ति। अनन्तत्वे तावत् देश कल्याणगुणः सर्वे कल्याणगुणाः प्रविष्टाः। आमामाम्। तत्र ग्रन्थकृता किम् उक्तं चेत् प्रधानतया विभुत्वम् अस्ति। विभुत्वं तावत् ब्रह्मणः न असाधारणधर्मः, तथा च सः स्वीकर्तुं शक्यते, परन्तु विभुत्वं न जीवेन प्राप्यते मोक्षदशायाम् इति कृत्वा एवं यथाश्रुतार्थस्वीकारे बाध एव भवति इति कृत्वा यथाकृतरस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इत्यत्र द्वितीय भवति इत्यत्र अनुभवति इत्यर्थः स्वीकार्यः। एवञ्च इतः प्रेत्य तथा अनुभवति तद्धर्मावच्छिन्न प्रकारक अनुभववान् तद्धर्मावच्छिन्न प्रकारक ब्रह्म साक्षात्कारवान् इति अयमेव अर्थः स्वीकार्यः इति। तं यथा उपासते तथैव भवति। तथैव भवति इति एवकारेण अनतिरिक्तविषयकत्वमपि लभ्यते। यथा कृतरस्मिन् लोके पुरुषो भवति तथेतः प्रेत्य भवति इत्यनेन अन्यूनविषयकत्वं, तथैव भवति इत्यत्रापि तथैव अनुभवति इति। तथा अनुभवति तद्धर्मप्रकारक अनुभववान्, तथा एव अनुभवति इति एवकारेण तद्धर्मव्यतिरिक्तप्रकारकत्वाभाववद् अनुभववान् इति एतदपि लभ्यते। तथा च अतिरिक्तः धर्मः न भासते ब्रह्म साक्षात्कारदशायां। तथा एव अनुभवति इति सिद्धान्तो वा? अतिरिक्तः धर्मः न भासते इति न भासते इति सिद्धान्तः इति एतेषां सिद्धान्तः। आकारान्तरवर्जनम् इति अत्र रहस्यत्रयसारे उक्तं भवति। तत्तु न परमसिद्धान्तः भवितुमर्हति। आमामामाम् तत्र तत्र रहस्यत्रयसारोक्त कारिका अपि अत्र परिहारः उच्यते। ततः पूर्वं कश्चन प्रश्नः भवति, अनन्तत्वे सर्वेपि कल्याणगुणाः अन्तर्गताः किल? आम्। तर्हि तु सर्वान् कल्याणगुणान् इदानीं सः उपास्ते। आम्। सर्वान् कल्याणगुणान् उपास्ते चेत् सर्वेपि कल्याणगुणाः तत्रापि अनेन अनुभूयन्ते। तद् परन्तु सामान्यरूपेणैव तत्र विषयः इति वक्तव्यम्। अनन्तगुण यतः सर्वेपि गुणाः अनेन जीवदशायाम् अनुसन्धातुं न शक्यते। उपासनवेलायाम् अनन्तानां कल्याणगुणानां तद्व्यक्तित्वे उपासनं तु न सम्भवति। सामान्यतः एव अनुभवविषयः इति वक्तव्यं। सामान्यतः एव अनुभवविषयः तत्रापि भवति। अत एव न सर्वज्ञत्वहानिः इति ग्रन्थकृता परिह्रियते। सामान्यतयैव सः अत्र अनुभवति, तत्रापि तथैव अनुभवति चेत् सर्वज्ञत्वं न भवति किल? तत्र गत्वा विशेषरूपेण अनुसन्धानं कर्तव्यं किल? आम्, तत्र द्वेधा तस्य परिहारः उच्यते। प्रथमं
प्रथमं सर्वज्ञत्वहानिः खलु चेत् न सामान्यतया भासते इति। न सामान्यतया भासते चेत् न अलम्, यतः सामान्यतया भानं तु अस्माकमपि भवति। सर्वम् इति प्रत्ययगोचरत्वं सर्वेषामपि पदार्थानाम् अस्ति, सामान्यतया भानम् अस्माकमपि अस्ति। विशिष्य एव भानमस्ति तेषाम् इति, तेषां सर्वज्ञत्वं प्रतिपादनीयम् इति चेत् तत्र उच्यते अहं सर्वज्ञत्वं भवितुमर्हति। ब्रह्मानुभवः अस्य यथा अस्ति तस्मिन्नेव ज्ञाने सर्वेषामपि पदार्थानां भानम् इति नियमः नास्ति। ब्रह्मानुभवप्रकारः अयम्, अस्यैव अन्यज्ञानं, तस्मिन् ज्ञाने अन्येषां गुणानामपि भानम् इति एवं भवितुमर्हति इति ग्रन्थकृता तथा न्यायशास्त्रदिशा उक्तम्। अस्माकं शास्त्रदिशा तु अस्य एकस्यैव ज्ञानस्य अन्योपि प्रसरः विद्यते, तस्मिन् प्रसरे अन्यः अपि विधीकृतः इति कृत्वा न सर्वज्ञत्वहानिः इति एवं वक्तव्यम् इति। अत्र उपपादनम् अन्यदपि उच्यते, ब्रह्मणि विद्यमानानां सर्वेषामपि धर्माणाम् अत्र प्रकारतावच्छेदकत्वम् इति चेत् तर्हि अनवस्थादोषः भवति इति। सर्वेपि धर्माः तत्र प्रकारतावच्छेदकतया भवन्ति इति चेत् तर्हि अनवस्थादोषः भवति इति। यथा ब्रह्मणि सत्यत्वम् अस्ति इति कृत्वा सत्यत्वत्वावच्छिन्न प्रकारताक ज्ञानविषयः भवति ब्रह्म साक्षात्कारवेलायाम्। तर्हि ब्रह्मणि सत्यत्वत्वावच्छिन्न प्रकारताक ज्ञानविषयत्वम् अस्ति इति सः धर्मः इदानीं भासते इति वक्तव्यं प्रकारतया। तर्हि सत्यत्वत्वावच्छिन्न प्रकारताक ज्ञानविषयत्वत्वावच्छिन्न प्रकारताक ज्ञानविषयत्वं तस्मिन् अस्ति इति वक्तव्यम्। तर्हि सः धर्मः इदानीम् अस्ति ब्रह्मणि इति एवम् अनवस्था भवेत्। अतः विद्यमानानां सर्वेषामपि धर्माणां प्रकारतावच्छेदकतया भानम् इति न स्वीकार्यमेव इति उक्तरीत्या एव तत्कर्तुं न्यायः इति उक्तम्। तत्र प्रधान आक्षेपः उक्तरीत्या नाम निष्कर्षः कः? निष्कर्षः यद्धर्मावच्छिन्न नाम विशेष्य असाधारण धर्म व्यतिरिक्त यद्धर्मावच्छिन्न प्रकारताक उपासनवान् यः अत्र सः तत्र फलदशायां तद्धर्मावच्छिन्न प्रकारताक ब्रह्मविशेषक अनुभववान् भवति, ब्रह्मविशेषक अनुभववान् भवति। तर्हि इतः परं वेदान्ताचार्यैः किम् उक्तं तत्र? वेदान्ताचार्यैः अत्र उपासितगुणादेर्या प्राप्तौ अपि अपहिष्क्रिया सा तत्ग्राह्य नाकारान्तरवर्जनम्। अन्तिमपादे एव विरोधः। नाकारान्तरवर्जनम् इति तत्र उक्तमस्ति। नाकारान्तरवर्जनम् इति आकारान्तरवर्जनं नास्ति। आकारान्तरवर्जनं तावत् तत्कर्तुन्यायविषयः नयविषयः नास्ति, अपि तु उपासितगुणादेः यः फलदशायां बहिष्कारः सः नास्ति इति तावदेव तत्कर्तुन्यायविषयः इति तस्मात् तस्याः कारिकायाः अर्थः उच्यते। तर्हि तेन विरोधः खलु इति चेत् तत्र एवम् उक्तं। कथं विरोधः? विरोधं वदतु। नाम प्राप्तौ अपि अबहिष्कारः इत्यनेन उपासितगुणादेः या प्राप्तौ अपि अबहिष्कारः इत्यनेन उपासनविषयगुणविषयकत्वं ब्रह्मानुभवस्य उक्तं, ब्रह्मसाक्षात्कारस्य अन्यूनविषयकत्वम् इति एतत् तस्मात् फलति। नाकारान्तर्वर्जनम् इत्यनेन उपासितगुण उपासन अविषयगुण अविषयकत्वम् इति एतत् आकारान्तरवर्जनम्। तत् विषयः नास्ति, नाम अनतिरिक्तविषयकत्वं तत्कर्तुन्यायविषयः नास्ति
उपासन विषय भिन्नोपि विषयः भवति इत्यर्थः नाकारान्तरवर्जनम् किल तत्र आकारान्तरस्य वर्जनं ग्राह्य ओ आकारान्तरस्य वर्जनं न इत्युक्तौ उपासने यः आकारः नास्ति सः नास्ति इति न सोऽपि भवितुमर्हति इति परन्तु तत्र एवमस्ति सा तत्कर्तुनय ग्राह्य इति तत्कर्तुनयस्य विषयः आकारान्तरवर्जनं न उपासित गुणादेः या अबहिष्क्रिया उपासित गुणादेः या अबहिष्क्रिया प्राप्तौ अपि अबहिष्क्रिया अत्र ये गुणाः उपासिताः ते गुणाः प्राप्तिदशायां न सन्ति इति न तावदेव उक्तं तावता अन्ये गुणाः न सन्ति इति न एते गुणाः अवश्यं भविष्यन्ति अन्ये गुणाः न इति न अन्ये गुणाः न भवन्ति इति न अन्ये गुणाः न भविष्यन्ति इति न तत्कर्तुं न्यायविषयः तथा व्याख्यानं तत्कर्तुं नय ग्राह्य इति अयम् अर्थः एतैः कथं क्रियते इति अनन्तरं वदतु प्रथमतः विरोधः सम्यक् वक्तव्यः स्पष्टीकर्तव्यः विरोधार्थमेव वदामि तत्क्रतु नय ग्राह्य इति अस्ति प्रथमतः अबहिष्क्रिया ग्राह्य आकारान्तरवर्जनं न ग्राह्य अनन्ताचार्य मते तत्तु न्यायः पुनः एकवारम् उच्यताम् आदोक्तरीत्या यत्र देशविशेषावच्छिन्न ब्रह्मसाक्षात्कारः तत्र स्वजन्यत्व स्वान्यून अनतिरिक्तविषयकत्व उभयसम्बन्धेन उपासना प्रतिष्ठत्वम् तर्हि मोक्षे उपासना अन्यून अनतिरिक्तविषयकः ब्रह्मसाक्षात्कारः भवति एवं अर्थः एवमर्थः अत्र वेदान्तदेशिक तैः वेदान्ताचार्यैः उक्तमस्ति अत्र आचार्यैः किम् उक्तं नाकारान्तरवर्जनम् इत्युक्तं तर्हि आचार्याणां स्वामिनाम् अभिप्रायः कः स्वामिनाम् अभिप्रायः कः अन्यून अतिरिक्तविषयकत्वं नास्ति अतिरिक्तविषयकत्वं भवितुम् अर्हति இது அங்க கண்டிப்பா இருக்கும் இந்த உபாசனம் பண்ணச்சே எந்த குணங்களை இவன் உபாசனம் பண்ணானோ அந்த குணங்கள் கண்டிப்பா இருக்கும் மற்ற குணங்கள் மோட்சத்துல இருக்கோ இல்லையோ அது வேற விஷயம் இது கண்டிப்பா இருக்கும் அப்படின்னு அவர் சொன்னார் அதுக்கு விரோதம் வருது இதுதான் அங்க இருக்கும்னு நீங்க சொன்னாங்களே அப்படின்னு அதுக்கு இவரும் சமாதானம் சொல்றார் இவர் நாகாராந்தர வர்ஜனம் அப்படிங்கிறதுக்கு உபாசன அவிஷய குண அவிஷயகத்துவம் அப்படிங்கறதுல தாத்பரியம் சொல்ல முடியாது யதோஹி உபாசன அவிஷய குணः इत्येव कश्चन अप्रसिद्धः सर्वेषां गुणानां उपासना विषयत्वात् இப்படிங்கிற அளவுக்கு சுவாமி தேசிகனுக்கு தாத்பரியம் நாகாராந்தர வர்ஜனம் ஆகாராந்தர வர்ஜனம் इति एतत् अत्र कर्तुं शक्यते यतः आकारान्तरम् इति एतदेव किञ्चित् आकारान्तरमेव नास्ति आकारान्तरमेव किञ्चित् प्रसिद्धम् इति अर्थवर्णनं तर्हि आकारान्तरम् अप्रसिद्धं चेत् प्रकृतस्थले कथम् अन्यून अनतिरिक्तविषयकत्वम् इत्यनेन उच्यते चेत् अन्यूनविषयकत्वम् इत्यत्र यथा तद्वदेव अनतिरिक्तविषयकत्वमपि किञ्चित् परिष्क्रियते अन्यूनविषयकत्वं नाम उपासना निवर्त्य संशय निवर्तकतावच्छेदक विषयतावत्वम् नाम उपासना समानाकारं यद् ज्ञानम् उपासना इति ज्ञानम् उच्यते तादृशज्ञानेन यः संशयः निवर्त्यते तत्र विद्यमाना या विषयिता तादृशविषयिता ब्रह्मसाक्षात्कारेऽपि भवति इति
उपासन संशय संशय निवर्तकता आश्रय संशय निवर्तकता विच्छेदक वक्तुम् निवर्तकतावच्छेदक विषयितावत्वम् इति उक्तं उपासन अनिवर्त्य संशय निवर्तकता विच्छेदक विषयता शून्यत्वम् इति अतिरिक्त विषयकत्वम् अतिरिक्त विषयकत्वम् आम् इति एतद् इति अत्र उक्तं परन्तु उपासना अविषय गुणा एव अप्रसिद्धाः इति कथं वक्तुं एव अप्रसिद्धाः उपासना अविषयाः गुणा एव अप्रसिद्धाः तन्मते नाम अनन्ताचार्य मते उपासना अविषयाः अप्रसिद्धाः अतः उपासन विषय उपासना अनिवर्त्यः यः संशयः सः संशयः अप्रसिद्धः एव उपासना अनिवर्त्य संशयो नाम उपासना अनिवर्त्य संशयः स्थाणुर् वा पुरुषो वा इति संशयः कः संशयः अस्माकं संशयः अस्मन्निष्ठ संशयः मुक्तात्मनि कोऽपि संशयः तथा नास्ति उपासना अनिवर्त्य संशयः मुक्तात्मनि ईश्वरे नास्ति अस्मासु वर्तते तन्निवर्तकतावच्छेदक विषयता शून्यत्व तन्निवर्तकता विच्छेदक विषयता शून्यत्वं ब्रह्म साक्षात्कारे उच्यते ब्रह्म साक्षात्कारस्तु तथा वक्तव्यं वा कथमस्ति आचार्यरेव तत्र भावप्रकाशे अस्य या टिप्पणी दत्ता तत्र उदाहरणतया एवम् उक्तं शाण्डिल्यविद्यायाम् अपहतपाप्मत्वादीनाम् अनुसन्धानं नास्ति तर्हि ब्रह्म अपहतपाप्मा इति अनुसन्धानं शाण्डिल्यविद्योपासकः क्रियते उपासकेन क्रियते ब्रह्मानुभवे तर्हि तत्र ब्रह्म अपहतपाप्मा न इति चिन्तनं तु न क्रियते शाण्डिल्यविद्योपासकेन इति कृत्वा ब्रह्म अपहतपाप्मा न वा इति अयं संशयः शाण्डिल्य विद्य उपासक चिन्तनेन अनिवर्त्यः इति कृत्वा उपासन अनिवर्त्य संशय निवर्तकतावच्छेदक विषयिता इत्यनेन अपहतपाप्मत्वावच्छिन्न विषयिता तादृश विषयिता शून्यत्वं शाण्डिल्य विद्या मोक्षदशायां भवति मोक्षदशायाम् अपहतपाप्मत्वं ब्रह्मणि न भासते तस्य एतेवम् एतेषां सिद्धान्तः एवमेव कालिकायाः अर्थं शाण्डिल्य विद्यायां मोक्षदशायाम् अपहतपाप्मत्वं न भासते वा अवडेन उपासन वेळेल अपहतपाप्मत्व अनुसन्धानं न कृतम् उपासन वेलायां न भासताम् मोक्षदशायाम् अस्य अपहतपापत्वम् अस्ति जीवस्य तद् आविर्भवति परन्तु ब्रह्मणि तदस्ति इति न भासते तस्य भासते एव ब्रह्मणः सर्वे गुणाः भासन्ते मोक्षकाले तथा ब्रह्मणः नो चेत् सिद्धान्तहानिः तदेव अपहतपाप्मत्वत्वावच्छिन्न विषयिता नास्ति मोक्षकाले वा भासते सामान्याकारेण भासते ब्रह्मगुणत्वेन अपहतपाप्मत्वं भासते नाम ब्रह्मगुणत्वत्वावच्छिन्न अपहतपाप्मत्वनिष्ठ विषयिता तत्रापि अस्ति अपहतपाप्मत्वनिरूपित विषयिता तस्मिन्नपि ब्रह्म कश्चन शाण्डिल्य विद्याम् अनुतिष्ठति सः मुक्तः भवति मुक्तिकाले ब्रह्मणि अपहतपाप्मत्वं सः अनुसन्धत्ते वा न वा अपहतपाप्मत्वं ब्रह्मगुणत्वेन अनुसन्धत्ते अपहतपाप्मत्वत्वेन न अनुसन्धत्ते तथा न वक्तव्यं तथा चेत् இது சொல்றடி கிரந்தகாரரோட இது சொல்ற கிரந்தகாரர் கூட அப்படி சொல்ல முடியுமா அவரால மோட்ச தசையில இதெல்லாம் அதிருப்த விஷயத்தை சொல்ல முடியாம விடும் அப்படி இருக்கக்கூடாது ஏன்னா அபகத பாப்பத்துவத்தை
அபகத பாப்பத்வே அங்க வந்து அனுசந்திக்கிறேன் அப்படி இங்க வேணா சொல்லலாம். அங்க அனுசந்திக்கலன்னு சொன்ன சர்வஜத்துவ ஹானி. இல்லையே அடியான் சர்வஜத்துவம் தான் வந்து இப்படித்தானே இது சொல்லிட்டார். பிரம்ம அனுபவத்துல பிரம்ம அபகத பாப்மான்னு இவனுக்கு ஞானம் கிடையாது. பிரம்ம அபகத பாப்மா அப்படின்னு ஞானம் கிடையாது. பிரம்ம அனுபவம் இவனுக்கு இப்படி இருக்கு. வேற ஒரு ஞானத்துல பிரம்மத்துல இருக்கிற அபகத பாபத்துவம் இவனுக்கு பாசிக்கிறது அப்படிங்கறத இவர் சமர்ப்பணம் பண்ணிருக்கு. ஏகேன ஞானே ஜீவஸ்ய சர்வஜ்ஞம் உபபாதயதி நாஸ்தி நியமः इति ग्रन्थकृताम् आशयः. मुक्तानामपि भिन्न भिन्न अनुभवः भवति. एकस्य एकः अनुभवः अन्यः अनुभवः जायाति. सिद्धान्ति एव. இல்ல அப்படி வேணும், அப்படி வச்சுக்கலாம். முக்தாத்மா கூட ஞானத்துக்கு பின்ன பின்ன பிரசரங்கள் இருக்கு. ஒரு பிரசரத்துல சாண்டில்ய வித்யையுடைய பலமாக ஒரு பிரசரம் இருக்கு. அந்த பிரசரத்துல அபகத பாப்பத்துவத்துக்கு விஷயத்துவம் இல்லை. அப்படிதான் என்ன அர்த்தம் கடைசியில கிடைக்கும்னா, முக்தாத்மாவுக்கு அபகத பாப்பத்துவ ஞானம் வருது, அது சாண்டில்ய வித்ய பிரயுக்தம் இல்லை. இதுதான் தாத்பரியம். முக்தாத்மாவுக்கு அபகத பாப்பத்துவ ஞானம் வருது, பிரம்மணி அபகத பாப்பத்துவ ஞானம் வருது, சாண்டில்ய வித்யா பிரயுக்தம்னா இருக்குது. இல்லைன்னா சர்வஜனா இருக்க முடியாது. இருக்கு, சாண்டில்ய வித்யா பிரயுக்தம் இல்லை. அதானப்பா? तथा च किं प्रयुक्तं? शाण्डिल्य विद्या प्रयुक्तं नो चेत् किं प्रयुक्तं तत्? அது வந்து அவருக்கு தர்மபூத ஞானத்துக்கு விகாசம் வந்துடுது. சர்வகர்ம க்ஷயம் வந்துட்டதுனால, சர்வகர்ம க்ஷயம் வந்து தீ சங்கோச்ச பிரணாச்சம் வந்துட்டதுனால எல்லாம் வாசிக்கிறாங்க. அது வாசிக்கிறதுல இந்த அம்சம் வாசிக்கிறதுக்கு இது காரணம். இந்த அம்சமும் சர்வகேத்துனாலே வாசிக்குமே. ஆமா. இப்ப இதுக்கு மேல ஒரு கேள்வி கேட்கலாம். இப்ப சாண்டில்ய வித்யா பிரயுக்தமா இல்ல அப்படின்னா, சாண்டில்ய வித்யா வந்து சர்வகர்ம க்ஷயத்துக்கு காரணம் இல்லையா அப்படின்னா, சாண்டில்ய வித்யா சர்வகர்ம க்ஷயத்துக்கு காரணம்தான். சர்வகர்ம க்ஷயத்தினால எல்லா தர்மங்களும் பகவன் நிஷ்டமாக இருக்கிற எல்லா தர்மங்களும் பாதிக்கிறது, பரிபூர்ண பிரம்மானுபவம் வருது, அதுல சம்சயம் இல்லை. அதுல இந்த அம்சத்துல தத்கர்த்து நியாயத்தினால் இந்த அம்சம் தெரியுது. தத்கர்த்து நியாயன அயம் அம்சம் நியாயத்தை சாண்டில்ய வித்யா மட்டும் பண்றவனுக்கு இது இல்லை அப்படின்னா இது அவசியம் இல்லைன்னு ஆயிடாது. அடியே அவசியம் இல்லைன்னு அவசியம் இல்லையே. சாண்டில்ய வித்யை தகர வித்யில இருக்கிற குணங்கள்ல சாண்டில்ய வித்யை நிஷ்டன் வந்து அனுஷ்டிக்க போறது இல்லையே, அனுஷ்டிக்க போறது இல்லை. தத்கிருத நியாயத்தோட அர்த்தம் இதுதான். சாண்டில்ய வித்யை அனுஷ்டிச்சால் இது இந்த குணங்கள்லாம், இதுல அனுஷ்டிக்கப்படுற குணங்கள்லாம், உபாசிக்கிற குணங்கள்லாம் அங்க பாசிக்கும். அதானப்பா? நான் ரொம்ப நாளுக்கு முன்னாடி இந்த விஷயத்தை ஐஷியனுடைய 70வது நட்சத்திரத்துல எங்கேயோ நான் சென்னையில் இந்த விஷயம் சொன்னேன். 2 வருஷத்துக்கு முன்னாடி சொன்னேன். ஆழ்வார்பேட்டையில ஒரு ஆழ்வார்பேட்டையில ஒரு கிரகம், அந்த கிரகத்துல ஐஷியர் எழுந்தார். ஒருவேளை சுகம் நடந்தது, ஒரே வேளை மத்தியானத்துல சாயங்காலம் வரைக்கும். அதுல இந்த விஷயம் சொன்னேன். ஆழ்வார்பேட்டையில ஒரு கிரகம் அது பெரிய கிரகம். அந்த ஆஞ்சநேயர் கோவில் பக்கத்துல அடியேன், அந்த ஆஞ்சநேயர் கோவிலுக்கு எதிர்கொள்ள ரோட்ல இருந்து அங்க 3வது 4வது சொன்னது 1970. உபாசித குணாதேர்யா பிராப்தாமபி அபஹிஷ்க்ரியா சா தத்கர்த்துமய கிராஹ்யா. அது வரைக்கும் ஒரு காரணம். அப்போ கிராஹ்யா சா கா அப்படின்னு கேட்டணும். யா அபஹிஷ்க்ரியா உபாசித குணாதேஹே யா அபஹிஷ்க்ரியா சா தத்கர்த்துமய கிராஹ்யா. வெரி முடிஞ்சு. तस्य भानम् अवश्यं भवति इति मोक्षकाले तन्मात्रं न नाकारान्तरवद्रम् अन्यापि गुणाः भासन्ते एव. सर्वे गुणाः भासन्ते, येषु भासते एव, हेतु भासते एव इति मात्रं तत्कृतन्यायस्य सर्वे गुणाः भासन्ते अर्थमिल्ल.
சர்வே குணாக வஸ்துதா பாசந்தே. ஆனா இந்த நாகாராந்த வர்ஜன அந்யான ஆகாரான் ந வர்ஜயதி. இது தடுக்கல. விரோதத்தை இந்த தத்கிருத நியாயத்தை சின்னாண்டவன் பண்ணிருக்க தத்கிருத நியாய விசாரம் அடே அதுவும் அது அடுத்த வார்த்தைக்கு அடுத்த வழக்கு சொல்லிருக்காங்க. அடே அதுக்கு இது பூர்வபக்ஷமாவே கட்டமே வந்து அந்யூன அனதிரிக்த ரூபேணன்னு சொன்னதுனாலதான் கட்டம் வந்து அந்யூன ரூபேணன் வந்துட்டுனா கட்டம் இல்ல, அனதிரிக்த ரூபேணதான் கட்டம். அனதிரிக்த ரூபேண கட்டம் வந்தது இல்ல அனத் तत्रैव इदम् उच्यते अन्यून अनतिरिक्त विषयकत्वम् इति सिद्धान्तितं प्रकृतस्थले वेदान्तदेशिकानां ग्रन्थविरोधः प्रतिपादितः तदनन्तरं परिहृतः तच्च वेदान्तदेशिकानां ग्रन्थस्य कथञ्चित् व्याख्यानेन एवं व्याख्यानं कर्तव्यम् इत्यत्र किं प्रमाणमिति चेत् तत्र भाष्यप्रमाणम् उक्तम्। शरीरे भावाधिकरणे किं प्रत्यगात्मा तावत् कर्तृत्वादिविशिष्टतया अनुसन्धेयः उत प्रजापतिवाक्योक्त अपहतपापत्वादिविशिष्टतया अनुसन्धातव्यः इति तत्र संशये पूर्वपक्षः कर्तृत्वादिकमेव इदानीम् अस्ति। तथैव अन्य यादिषु आत्मनः शरीरे भावात् आम् के आत्मनः शरीरे भावात् कर्तृत्वादिकमेव अनुसन्धेयः इति एके। आत्मनः शरीरे भावात् न शरीरे भाव शरीरे विद्यमानत्वात् शरीरे विद्यमानत्वात् न एतादृश आकारेणैव आत्मनः शरीरे एतादृश आकारेणैव विद्यमानत्वात् तदर्थम्। तत्र एतदपि पूर्वपक्षे उक्तं तर्हि यागादि कर्त्र एवमेव आत्मानुसन्धानं क्रियते अहं कर्ता इत्यादि रीत्या तर्हि तथैव अनुसन्धातव्यम् इति पूर्वपक्षः। सिद्ध व्यतिरेकस्तद्भावभावित्वात् न तु उपलब्धिवत् इत्यत्र व्यतिरेकः इत्यनेन मोक्षदशायां प्रत्यगात्मनः संसारदशातः यः व्यतिरेकः नाम अपहतपापत्वादिः अनुसन्धातव्यः तद्भावभावित्वात् अनुसन्धाने तेषां गुणानां भावे एव मोक्षदशायां तेषां गुणानां भावित्वात् इति एवम् उक्तं। तत्र भाष्यकाराणां वचनमपि प्राप्याकार एव अनुसन्धातव्यः अनुसन्धेयः इति एवमस्ति। प्राप्याकार एव अनुसन्धेयः इति अस्ति। तेन अनतिरिक्तविषयकत्वं तत्र अभिमतं यतः अत्र अपहतपापत्वादिकं तेषाम् अनुसन्धानं न कृतम् इति चेत् प्राप्यदशायामपि तेषां प्राप्तिः न स्यात्। अपहतपापत्वादीनां प्राप्तिरस्ति इति श्रुत्या उक्तं। तर्हि अत्र अनुसन्धानं कर्तव्यम् इत्येव अर्थः इति तत्र अर्थवर्णनं कृतं। तदनुसारेण अनतिरिक्तविषयकत्वं भाष्यकाराभिमतम् इति ज्ञायते। तथा च नाकारान्तरवर्जनम् इत्यनेन अनतिरिक्तविषयकत्वं तत्कर्तृन्यायविषयः नास्ति इति वेदान्ताचार्याणाम् आशयः न भवेत्, अपि तु आकारान्तरस्य अप्रसिद्धेः तस्य वर्जनं कर्तुं न शक्यते इति एतावनेव तेषाम् आशयः भवितुमर्हति इति प्रकृत अनन्ताचार्याणाम् आशयः। तत्र श्रीमत्पादुकासेवक रामानुजमुनिभिः अयं न तत्र अधिकरणार्थः अयं नास्ति इति तत्र किञ्चित् ईषद्भेदः तत्र प्रदर्श्य आकारान्तरवर्जनम् इति वस्तुतः प्राप्याकार एव अनुसन्धेयः इति भाष्यस्य अयोगव्यवच्छेदः अर्थः तथैव भाति परन्तु एतैः अन्ययोगव्यवच्छेदरीत्या स्वीकृतम्। एतावदस्तु अद्य நானே ஒரு விஷயம் சொல்லணும்னு நினைச்சேன். லகு சித்தாந்தத்துல அடுத்த சொல்றேன். லகு சித்தாந்தத்துல
விரோதாத் அப்பிரமாணத்வாத் சித்தசுத்தி யோஜனா திருக்குல்யம். இந்த இடங்கள்ல அனுமான ரீதியா சொல்றான். இந்த இடங்கள்ல அனுமானங்கள் யோசிக்கணும். அனுமானம்னா பரிஷ்காரமான அனுமானம் இல்லை, சாதாரணமா பக்ஷம் சாத்தியம் ஏத்து அப்படி அனுமானங்களா சொல்றான். அத சொல்லலாம்னு பார்த்தேன். நான் அடுத்த தடவை சொல்றேன். இன்னும் நிறைய பேர் வரலையே, நிறைய பேர் தெரியாத குரூப்ல போட்டிருக்கிறவாளே எல்லாரும் வரல. குரூப்ல இன்னும் 2 பேர் தான் வரல. ஸ்ரீகாந்த் அப்புறம் ரங்கநாதன் இவன் 2 பேர் போட்டிருந்தது. ஷார்ட் நோட்டீஸ் அடி இன்னும் வேற அபிப்பிராயமா இருந்து தெரிவிக்கலையான்னு கொஞ்சம் ஒரு வாட்டி லிஸ்ட பாத்துட்டோம்னா எல்லாருக்கும் சொல்லுவேன். அப்படி இல்ல, இவன் ஸ்ரீகாந்த் வரல, அவனை பத்தி இன்னும் ரங்கநாதன் போட்டிருந்தது. நம்ம இவர் வேலுக்கு ரங்கநாதன் பேர் வருந்தது நேற்று. ஆட் ஆயிடுச்சு. லிஸ்ட் போட்டுருங்க. அவர் ரெஸ்பாண்ட் பண்ணுங்க. அவர் தான் மிச்சம் எல்லாரும் குடும்பம் வைக்கிறோம். ராம்ஜி ராம்ஜி அவருக்கு எம்ஏ பரீட்சை போயிட்டு இருக்குங்கிறது சொன்னார். அடியன் நேத்து தான் இது பண்ணேன். இன்னைக்கு மதுராந்தகம் வந்து ஷார்ட் நோட்டீஸ் சார், எல்லாரும் நேத்து முந்தா நேத்து தான் கொடுத்துருக்கோம். சிம்ஹாய கல்யாண குணசாலினே ஸ்ரீமதே வெங்கடேசாய வேதாந்த பிரவே நமः. ரொம்ப சந்தோஷம். முகுந்தர் நீர் கூட அடுத்த விஷயம் சொன்னாங்க. அடியன் அவசியம்.